सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द इति श्रीमद्भागवतमाहात्म्यं मून्रावद् अध्यायम् भक्तिயின் துயரம் நீங்குதல். नारद उवाच ज्ञानयज्ञं करिष्यामि शुकशास्त्रकथोज्ज्वलं भक्तिज्ञानविरागाणां स्थापनार्थं प्रयत्नतः कुत्र कार्यो मया यज्ञः स्थलं तद्वाच्यतां इह महिमा शुकशास्त्रस्य वक्तव्यो वेदपारगैः कियद्भिर्दिवसैः श्राव्या श्रीमद्भागवती कथा को विधिस्तत्र कर्तव्यो ममीदं ब्रुवुतां इतः कुमार ऊचुः शृणु नारद वक्ष्यामो विनम्राय विवेकिनी गङ्गाद्वारसमीपे तु तटम् आनन्दनामकं नाना ऋषिगणैर्जुष्टं देवसिद्धनिषेवितं नानातरुलताकीर्णं नवकोमलवालुकं रम्यं एकान्तदेशस्थं हेमपद्मसुसौरभं यत्समीपस्थजीवानां वैरं चेतसि न स्थितं ज्ञानयज्ञस्त्वया तत्र कर्तव्यो ह्यप्रयत्नतः अपूर्वरसरूपा च कथा तत्र भविष्यति पुरस्तं निर्बलं चैव जराजीर्णकळेवरं तद्वयं च पुरस्कृत्य भक्तिस्तत्रागमिष्यति यत्र भागवती वार्ता तत्र भक्त्यादिकं व्रजेत् कथाशब्दं समाकर्ण्य तत्रिकं तरुणायते सूत उवाच एवमुक्त्वा कुमारास्ते नारदेन समं ततः गङ्गातटं समाजग्मुः कथापानाय सत्वराः यथा यातास्तटं ते तु तदा कोलाहलोऽप्यभूत् भूर्लोके देवलोके च ब्रह्मलोके तथैव च श्रीभागवतपीयूष पानाय रसलम्पटाः धावन्तोऽपि आयुः सर्वे प्रथमं ये च वैष्णवाः भृगुर्वसिष्ठश्यवनश्च गौतमो मेधातिथिर्देवलदेवरातो रामस्तथाघादिसुतश्च शाकलो मृकण्डुपुत्रा त्रिजपिप्पलादाः योगेश्वरो व्यासपराशरौ च छायाशुको जाजलि जग्नुमुख्याः सर्वेऽप्यमी मुनिगणाः सहपुत्रशिष्याः स्वस्त्रीभिराययुः अतिप्रणयेन युक्ताः वेदान्तानि च वेदाश्च मन्त्रास्तन्त्राः समूर्तयः दशसप्तपुराणानि षट्शास्त्राणि तथा ययुः गङ्गाद्याः सरितस्तत्र पुष्करादिसरांसि च क्षेत्राणि च दिशः सर्वाः दण्डकाधिवनानि च नघादयो ययुस्तत्र देवगन्धर्वदानवाः गुरुत्वा तत्र नायातान् भृगु सम्बोध्य चानयत् दीक्षिता नारदेनाथ दत्तमासनम् उत्तमं कुमारा वन्दिता सर्वैः निषेधो कृष्णतत्पराः वैष्णवाश्च विरक्ताश्च न्यासिनो ब्रह्मचारिणः मुखभागे स्थितास्ते च तदग्रे नारदस्थितः एकभागे ऋषिगणाः तदन्यत्र दिवौकसः वेदोपनिषदोऽन्यत्र तीर्थान्यत्र स्त्रियोऽन्यतः जयशब्दो नमः शब्दः शङ्खशब्दस्तथैव च चूर्णलाजाप्रसूनानां निक्षेपः सुमहानभूत् विमानानि समारुह्य
कियन्तो देवनायकाः कल्पवृक्षप्रसूनैस्तान् सर्वांस्तत्र समाकिरन् सूत उवाच एवं तेष्वेकचित्तेषु श्रीमद्भागवतस्य च माहात्म्यम् ऊचिरे स्पष्टं नारदाय महात्मने कुमारावूचुः अत ते वर्ण्यते अस्माभिः महिमा शुकशास्त्रजः यस्य श्रवणमात्रेण मुक्तिकरतले स्थिता सदा सेव्या श्रीमद्भागवती कथा यस्याः श्रवणमात्रेण हरिश्चित्तं समाश्रयेत् ग्रन्थो 18 स्कन्धसंहितः परीक्षिच्चुकसंवादः शृणु भागवतं च तत् तावत् संसारचक्रेऽस्मिन् भ्रमते अज्ञानतः पुमान् यावत् कर्णगता नास्ति शुकशास्त्रकथाक्षणं किं श्रुतैर्बहुभिः शास्त्रैः पुराणैश्च भ्रमावहैः एकं भागवतं शास्त्रं मुक्तिधानेन गर्जति कथा भागवतस्यापि नित्यं भवति यद्गृहे तद्गृहं तीर्थरूपं हि वसतां पापनाशनम् अश्वमेधसहस्राणि वाजपेयशतानि च शुकशास्त्रकथायाश्च कलां नार्हन्ति षोडशीम् तावत् पापानि देहेऽस्मिन् निवसन्ति तपोधनाः यावन्न श्रूयते सम्यक् श्रीमद्भागवतं नरैः न गङ्गा न गया काशी पुष्करं न प्रयागकं शुकशास्त्रकथायाश्च फलेन समतां नयेत् श्लोकार्धं श्लोकपादं वा नित्यं भागवतोद्भवं पठस्व स्वमुखेनैव यदीच्छसि परां गतिं वेदाधिर्वेदमाता च पौरुषं सूक्तिमेव च त्रयी भागवतं चैव 12 एव च द्वादशात्मा प्रयागश्च कालः संवत्सरात्मकः ब्राह्मणाश्चाग्निहोत्रं च सुरभिर्द्वादशी तथा तुलसी च वसन्तश्च पुरुषोत्तम एव च एतेषां तत्त्वतः प्राज्ञैः न पृथक् भावयिष्यते यश्च भागवतं शास्त्रं वाचयेत् अर्थतो निशं जन्मकोटिकृतं पापं नश्यते नात्र संशयः श्लोकार्धं श्लोकपादं वा पठेद्भागवतं च यः नित्यं पुण्यमवाप्नोति राजसूयाश्वमेधयोः उक्तं भागवतं नित्यं कृतं च हरिचिन्तनं तुलसीपोषणं चैव दीनूनां सेवनं समम् अन्तकाले तु येनैव श्रूयते शुकशास्त्रवाक् प्रीत्या तस्यैव वैकुण्ठं गोविन्दोऽपि प्रयच्छति हेमसिंहयुतं चैतद् वैष्णवाय दधाति च कृष्णेन सह सायुज्यं स पुमान् लभते ध्रुवम् आजन्ममात्रम् अपि येन शटेन किञ्चित् चित्तं विदाय शुकशास्त्रकथा न पीता चाण्डालवच्च करवद्भततेन नीतं मिथ्या स्वजन्म जननी जनि दुःखभाजा जीवच्चवो निगतितः स तु पापकर्मा येन श्रुतं सुखकथा वचनं न किञ्चित् दिक्तं नरं पशुसमं भुवि भाररूपम् एवं वदन्ति दिवि देव समाजमुख्याः दुर्लभैव कथालोके श्रीमद्भागवतोद्भवा कोटिजन्मसमुत्थेन पुण्येनैव तु लभ्यते
तेन योगनिधे धीमन् श्रोतव्या सा प्रयत्नतः दिनानां नियमो नास्ति सर्वदा श्रवणं मतं सत्येन ब्रह्मचर्येण सर्वदा श्रवणं मतम् अशक्यत्वात् कलो बोध्यो विशेषोऽत्र शुकाज्ञया मनोवृत्तिजयश्चैव नियमाचरणं तथा दीक्षां कर्तुमशक्यत्वात् सप्ताहश्रवणं मतं श्रद्धातश्रवणे नित्यं मार्गे तावद्धि यत्फलं तत्फलं शुकदेवेन सप्ताहश्रवणे कृतं मनसश्चाजयाद्रोगात् पुंसां चैवायुषः क्षयात् कलेर्दोषबहुत्वाच्च सप्ताहश्रवणं मतं यत्फलं नास्ति तपसा न योगेन समाधिना अनायासेन तत्सर्वं सप्ताहश्रवणे लभेत् यज्ञाद् गर्जति सप्ताहः सप्ताहो गर्जति व्रतात् तपसो गर्जति प्रोच्चैः तीर्थान्नित्यं हि गर्जति योगाद् गर्जति सप्ताहो ध्यानात् ज्ञानाच्च गर्जति किं ब्रूमो गर्जनं तस्य रे गर्जति गर्जति शौनक उवाच साश्चर्यम् एतत् कथितं कथानकं ज्ञानादिधर्मान् विघ्नय्य साम्प्रतं निःश्रेयसे भागवतं पुराणं जातं कुतो योगविदादिसूचकम् सूत उवाच यदा कृष्णो धरां त्यक्त्वा स्वपदं गन्तुमुद्यतः एकादशं परिश्रुत्यापि उद्धवो वाक्यमब्रवीत् उद्धव उवाच त्वं तु यास्यसि गोविन्द भक्तकार्यं विधाय च मच्चित्ते महती चिन्ता तां श्रुत्वा सुखमावह आगतोऽयं कलिर्घोरो भविष्यन्ति पुनः कलाः तत्सङ्गेनैव सन्तोऽपि गमिष्यन्त्युग्रतां यथा तथा भारवती भूमिः गोरूपेयं कमाश्रयेत् अन्यो न दृश्यते त्राता त्वत्तः कमललोचन अत सत्सुधयां कृत्वा भक्तवत्सलमाव्रज भक्तार्थं सगुणो जातो निराकारोऽपि चिन्मयः त्वद्वियोगेन ते भक्ताः कथं स्थास्यन्ति भूतले निर्गुणोपासने कष्टम् अतः किञ्चित् विचारय युद्धोद्धववच श्रुत्वा प्रभासे चिन्तयद्धरिः भक्तावलम्बनार्थाय किं विधेयं मयेति च स्वकीयं यद्भवेत् तेजः तच्च भागवते दधात् तिरोधाय प्रविष्टोऽयं श्रीमद्भागवतार्णवम् तेनेयं वाङ्मयी मूर्तिः प्रत्यक्षा वर्तते हरेः सेवनात् श्रवणात् पाठात् दर्शनात् पापनाशिनी सप्ताहश्रवणं तेन सर्वेभ्योऽप्यधिकं कृतं साधनानि तिरस्कृत्य कलो धर्मोऽयं ईरितः दुःखदारिद्र्यदौर्भाग्य पापप्रक्षालनाय च कामक्रोधजयार्थं हि कलो धर्मोऽयं ईरितः अन्यथा वैष्णवी माया देवैरपि सुदुस्त्यजा कथं त्याज्या भवेत् पुंभिः सप्ताहोतः प्रकीर्तितः सूत उवाच एवं नगाः श्रवणोरुधर्मे प्रकाश्यमाने ऋषिभिः सभायाम् आश्चर्यमेकं समभूत् तदानीं
तदुच्यते संशृणु शौनकत्वं भक्तिसुतौ तौ तरुणौ गृहीत्वा प्रेमैकरूपा सहसा विरासीत् श्रीकृष्ण गोविन्द हरे मुरारे नातीति नामानि मुहुर्वदन्ति तां चागतां भागवतार्थभूषां सुचारुवेषां ददृशुः सदस्याः कथं प्रविष्टा कथमागतेयं मध्ये मुनीनाम् इति तर्कयन्तः ऊचुः कुमारा वचनं तदानीं तथार्थतो निष्पतिताधुनीयम् एवं धीरसा ससुता निशम्य सनत्कुमारं निजगादनम्रा भक्तिरुवाच भवद्भिरद्यैव कृतास्मि पुष्टा कलिप्रनष्टापि कथारसेन क्वाहं तु तिष्ठां यधुना ब्रुवन्तो ब्राह्मा इदं तां गिरमोचिरेते भक्तेषु गोविन्दस्वरूपकर्त्री प्रेमैकदर्त्री भवरोगहन्त्री सा त्वं च तिष्ठस्व सुधैर्यसंश्रया निरन्तरं वैष्णवमानसानि ततोऽपि दोषाः कलिजायिमे त्वां द्रष्टुं न शक्ताः प्रभवोऽपि लोके एवं तदाज्ञावसरेऽपि भक्तिः तथा निषन्ना हरिदासचित्ते सकलभुवनमध्ये निर्धनास्तेऽपि धन्या निवसति हृदि येषां श्रीहरिर्भक्तिर्येका हरिरपि निजलोकं सर्वतातो विहाय प्रविशति हृदि तेषां भक्तिसूत्रोपनन्दः ब्रूमोद्यते किमधिकं महिमानम् एवं ब्रह्मात्मकस्य भुवि भागवताभितस्य यत्संश्रयान् निगतिते लभते सुभक्ता श्रोतापि कृष्णसमतामलमन्यधर्मैः इति श्रीपद्मपुराणे उत्तरखण्डे श्रीमद्भागवतमाहात्म्ये भक्तिकष्टनिवर्धनं नाम तृतीयोऽध्यायः।